ओम सुप्रभातम शुभमस्तु संस्कृत संसाधक संघस्य सर्वेभिः पूज्य पूज्याः मान्यमान्याः प्रिय प्रियाः सदस्याः सर्वानपि नमस्यामः। मधुमासोऽयम् अन्तिममासोऽयं वसन्तस्य मधोः माधव इति, माधवो नाम वैशाखः, चैत्रश्च वैशाखश्च मधुमासे गण्येते वेदेषु। मधुश्च माधवश्च वसन्तावृतौ इति उच्यते। बहु शोभनं, बहुकालादेव अस्मिन् सुगृहीतनामधेये संसाधकसङ्घे आगन्तुम् अशक्तो आसम्। मध्ये मध्ये शृणोमि, बहु शोभनं। छात्राः, अध्यापकाः, तरुणाः, संस्कृततपस्विनः सर्वे सम्भूय संस्कृतं जनभाषां विश्वभाषां भारतस्य ऐश्वर्यभाषां विदधीरन् तदर्थम् अस्माकं समः जयतु सफलो भवतु। सम्प्रति शृणोमि स्म अस्माकम् अन्तेवासिन्याः शिवान्याः, अपि च अन्तेवासी मित्रस्य डाक्टर् प्राणानन्दरथस्य बेङ्गलूरुस्थस्य वचनानि। बहु शोभनं। शिवानी अवोचत् एकत्र प्रेमा भक्त्या, प्रेमशब्दः पुंलिङ्गेपि नपुंसकलिङ्गेपि, नपुंसकं चेत् प्रेमप्रेमाणि प्रेमप्रेमणी प्रेमाणि इति रूपं, पुंलिङ्गे चेत् प्रेमा प्रेमाणौ प्रेमाणः, उभयथापि प्रेमभक्त्या इति समस्येत। यतोहि प्रेम्णः भक्तिः प्रेमभक्तिः, षष्ठीकवचनेपि उभयोः शब्दयोः, तत्र पुंलिङ्गान्तस्यापि नपुंसकलिङ्गान्तस्यापि तथैव रूपं प्रेम्णः इति। पुनः तत्र प्रेमभक्त्या इत्येव भवति नाम तत्र परस्परोपग्रहो जीवानां। यतोहि सम्प्रति संस्कृतं पुनः उज्जीवितं भवति, तेन एतत् काम्यते। विद्वद्भिरपि छात्रैरपि सर्वैः संस्कृतप्रेमिभिः परस्परम् अनुग्रहं कृत्वा, सहयोगं कृत्वा संस्कृतभाषायाः यादृक्शुद्धतमं रूपं, यावद्विश्वप्रसिद्धं रूपं श्रुतिषु स्मृतिषु पुराणेषु आधुनिकसंस्कृतवाङ्मये तादृग्रूपं पुनः उज्जीवतु। तेन च भारतस्य स्वात्मा प्रसीदतु, विश्वगुरुत्वं कल्पताम्। एतैः वचोभिः पुनः सर्वान् विनीतं प्रणम्य विरमामि। ॐ